दर्शनं देवदेवस्य दर्शनं पापनाशनं दर्शनं स्वर्गसोपानं दर्शनं मोक्षसाधनम्। दर्शनेन जिनेन्द्राणां साधूनां वन्दनेन च न चिरं तिष्ठति पापं छिद्रहस्ते यथोदकम्। वीतरागमुखं दृष्ट्वा पद्मरागसमप्रभं नेकजन्म कृतं पापं दर्शनेन विनश्यति। दर्शनं जिनसूर्यस्य संसारध्वान्तनाशनं बोधनं चित्तपद्मस्य समस्तार्थप्रकाशनम्। दर्शनं जिनचन्द्रस्य सद्धर्मामृतवर्षणं जन्मदाह विनाशाय वर्धनं सुखवारिदे। जीवादितत्त्वप्रतिदर्शकाय सम्यक्त्वमुख्याष्टगुणाश्रयाय प्रशान्तरूपाय दिगम्बराय देवादिदेवाय नमो जिनाय। चिदानन्दैकरूपाय जिनाय परमात्मने परमात्मप्रकाशाय नित्यं शुद्धात्मने नमः। अनन्तानन्त संसारा सन्तति छेदकारणं जिनराजपदाम्भोजा स्मरणं शरणं मम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जिनेश्वर, रक्ष रक्ष जिनेश्वर, रक्ष रक्ष जिनेश्वर।